नमः। स्वागतं भवतां सर्वेषाम् अस्मिन् पाठे। इदानीं पाठस्य विषयः अस्ति विशाखदत्तः, तदीयं व्यक्तित्वं, कृतित्वं च। अस्मिन् पाठे वयं विशाखदत्तस्य व्यक्तित्वविषये, तस्य कृतित्वविषये च अध्ययनं करिष्यामः। इतः पूर्वम् अस्माभिः भासकालिदासशूद्रकादीनां नाट्यकाराणां व्यक्तित्वं कृतित्वं च श्रुतं। तेषां व्यक्तित्वेभ्यः अस्माभिः बहु उपयोगी ज्ञानम् अर्जितम्। एतच्चापि अस्माभिः सुस्पष्टतया सम्यक्तया च ज्ञातं यत् भारतीयं संस्कृतनाट्यसाहित्यं कियद् उपयोगी अस्माकं जीवने अधुनापि वर्तते इति। अस्मिन्नेव क्रमे आगच्छन्तु, विशाखदत्तं तावत् पठामः। अस्य पाठस्य संरचना अस्माभिः इत्थं विनिर्धारिता, आदौ प्रास्ताविकं, ततः परं विशाखदत्तस्य जीवनवृत्तम्, अनन्तरं विशाखदत्तस्य रचनाः, तदनन्तरं विशाखदत्तप्रणीतनाटकानां सामान्यपरिचयः, अनन्तरं विशाखदत्तस्य नाट्यकला, नाट्यशैली वा विशाखदत्तप्रणीतनाटकानां लोकोपयोगित्वं च। वर्तमानसन्दर्भे विशाखदत्तप्रणीतनाटकानि कियद् उपयोगीनि सन्ति इति। इत्थम् अस्माभिः अयं पाठः उपसंहृतः। भवन्तः जानन्ति वेदादिशास्त्राणि अस्माकं कल्याणं कुर्वन्ति, पुरुषार्थचतुष्टयस्य साधनमपि कुर्वन्ति, परन्तु वेदादिशास्त्रेभ्यः पुरुषार्थचतुष्टयस्य साधनम् अत्यन्तम् आयासप्रदं भवति। अतः प्रागेव अस्माभिः नाट्यशास्त्रस्य उत्पत्तिविषये कथा श्राविता आसीत् यत् देवाः अपि एकं तादृशं साधनम् अपेक्षन्ते स्म यत् साधनं वेदानाम् अपेक्षया सरलतया चतुर्वर्गस्य प्राप्तिकारणं स्यात्। अतः तदेव साधनम् अस्ति नाट्यवेदः, नाट्यम्। अतः स्फुटमेव सर्वशास्त्रार्थसमन्विते अस्मिन् नाट्ये लोकस्य रुचिर् विशेषेण भवति। अतो नाट्यकाराणां समादरः समाजे समवलोक्यते। भारतीयनाट्यरचनापरम्परा अत्यन्तं प्राचीना समृद्धा च वर्तते। महाकविनां भासकालिदासशौमिल्लादीनाम् एव परम्परायां विशाखदत्तस्यापि अत्यन्तं गौरवपूर्णं स्थानं वर्तते। राजनीतिविषयम् आदाय संस्कृतवाङ्मयस्य तावत् भण्डागारे लालित्यपूर्णनाटकानां प्रणयनं कृत्वा विशाखदत्तस्य योगदानम् अत्यन्तं महत्त्वम् आवहति। विशाखदत्तेन तात्कालिकसामाजिकसन्दर्भं स्वीकृत्य भारतवर्षस्य राजनीतिः, धर्मनीतिः, नैतिकी दशा च यथार्थरूपेण प्रदर्शिता स्वीयेषु नाट्येषु। अस्य सम्पूर्णस्य पाठस्य अध्ययनेन भवन्तः विशाखदत्तस्य सम्पूर्णं जीवनवृत्तं ज्ञास्यन्ति, विशाखदत्तप्रणीतनाटकानां सामान्यं परिचयं ज्ञास्यन्ति, विशाखदत्तस्य नाट्यरचनाशैली कियदद्भुता वर्तते इत्यपि ज्ञास्यन्ति, विशाखदत्तप्रणीतनाटकानां वर्तमानकालिकं महत्त्वं सन्दर्भः अपि ज्ञास्यन्ति। आदौ विशाखदत्तस्य जीवनवृत्तविषये चर्चां कुर्मः। विशाखदत्तस्य जन्म राजकुले अभवत् इति मुद्राराक्षसस्य प्रस्तावनया एव ज्ञायते। तत्र प्रस्तावनायां मुद्राराक्षसस्य लिखितं वर्तते, आज्ञापितोऽस्मि परिषदा यथा अद्य सामन्तबटेश्वरदत्तपौत्रस्य महाराजपदभाग् पृथुसूनोः कविर्विशाखदत्तस्य कृतिं मुद्राराक्षसं नाम नाटकं नाटयितव्यम् इति। एतेन प्रतिभाति यत् तावत् विशाखदत्तः राजा आसीत्, पुनश्च कविरपि आसीत्। मुद्राराक्षसस्य प्रस्तावनायां विशाखदत्तेन यत्किञ्चिदपि स्वपरिचयः प्रदत्तः, तेन इति ज्ञातं भवति यत् अस्य पितामहः बटेश्वरदत्तः अथवा पृथुनामकः आसीत्, स च कस्यचित् देशस्य सामन्तपदे अभिषिक्तः अपि आसीत्। अस्य पिता भास्करदत्तः महाराज इति पदवीं लब्धवान् आसीत्। राजवंशे अस्य जन्म अभवत्, अतः राजनीतिविषयकं ज्ञानं सौकर्येण तस्य सुलभम् आसीत्। विशाखदत्तः राजनीतौ परमः प्रवीणः, विशेषतः कौटिल्ये अर्थशास्त्रे शुक्रनीतौ च अस्य पाण्डित्यम् अतीव प्रकाण्डम् आसीत्। विशाखदत्तः ज्योतिषशास्त्रस्य, दर्शनशास्त्रस्य, अन्येषामपि विविधशास्त्राणां विलक्षणं ज्ञानं धारयति स्म।
न्यायदर्शने तस्य असाधारणं प्रागल्भ्यम् आसीत्। विशाखदत्तः वैदिकमतानुयायी सन्नपि अत्यन्तम् औदार्यपरिपूरितमनः आसीत्। स बौद्धधर्मे आदरभावं प्रकटयति, परं जैनधर्मस्य कृते तेन क्वचित् अनास्था प्रकटिता। कारणं किमपि स्यात्, आत्मवृत्तलेखनस्य परिपाटी तु संस्कृतविदुषां प्रायः न दृश्यते। इयं पुरातनी परंपरा विशाखदत्तेनापि अनुपालिता एव, तथापि विविधप्रकारेण तथ्यानां प्रकाशनाय विद्वांसः यतन्ते। किञ्चित् च प्रकाशः तत्र विशाखदत्तस्य मुद्राराक्षसेनापि भवत्येव। विशाखदत्तः कदा अभवत् इति विषये मुद्राराक्षसस्य रचनाकालनिर्णयेन सम्यक् ज्ञातुं शक्यते। अस्मिन् विषये प्राप्तमतानां समीक्षणेन द्वौ विचारौ प्राप्येते। प्रथमः विचारः, विशाखदत्तः गुप्तवंशीयनृपतेः चन्द्रगुप्तद्वितीयस्य समये चतुर्थशताब्द्याः अन्तिमे काले अभवत् इति ज्ञायते, अथवा पञ्चमशताब्द्याः प्रारम्भे इत्यपि वक्तुं शक्यते। मुद्राराक्षस्य भरतवाक्ये उक्तमस्ति, वाराहीमात्मयोनेस्तनुमतनुबलाम् आस्थितस्यानुरूपां यस्य प्राग्दानकोटिं प्रलयपरिगता शिश्रिये भूतधात्री म्लेच्छैरुद्विज्यमाना भुजियुगमधुनामाश्रिता राजमूर्तेः स श्रीमद्बन्धुभृत्यश्चिरमवतु महीं पार्थिवश्चन्द्रगुप्तः। अर्थात् एतेन इति तु सुतरां स्पष्टं भवति यत् तत्कालीनः नृपतिः चन्द्रगुप्तः आसीत्, येन म्लेच्छैः पीड्यमाना इयं धरा वसुधा भारतवर्षं स्वकीयेन पौरुषेण तावत् त्रातम् इति। अतः चन्द्रगुप्तस्य समकालीनः विशाखदत्तेन भवितव्यः। द्वितीयः, विशाखदत्तस्य आश्रयदाता अवन्तीवर्मा मौखरी आसीत्, मौखरीवंशीयः नृपतिरासीत् इति। तस्य स्थितिकालः षष्ठशताब्द्याः अन्तिमः समयः, अतः विशाखदत्तस्य स्थितिः सप्तमशताब्द्यां स्वीकर्तव्या इत्यपि एकं मतम्। विशाखदत्तस्य समयविषयकविचारणायां त्रिषु प्रसङ्गेषु अवश्यं विचारः कर्तव्यः। प्रथमः प्रसङ्गः मुद्राराक्षसे चन्द्रग्रहणस्य घटना, यत्र बुधयोगेन पूर्णचन्द्रग्रहणे विप्रतिपत्तिः दर्शिता। सर्वमान्येन ज्योतिर्विदा वाराहमिहिरेण प्रख्याते बृहत्संहितानामके स्वग्रन्थे अस्य मतस्य खण्डनं कृतं वर्तते। अतः विशाखदत्तस्य समयः वाराहमिहिरात् पूर्वमेव स्वीकर्तव्यः इति तावद् विद्वांसः कथयन्ति। वाराहमिहिरस्य सर्वमान्यः समयः पञ्चमशताब्द्याः अन्तिमः भागः, नवत्युत्तरचतुःशतम् इस्बिए वर्षे वर्तते। द्वितीयः प्रसङ्गः अस्ति सप्तमाङ्के बौद्धधर्मस्य प्रशंसायाः। एतेन अनुमीयते यत् सप्तमशताब्दीतः पूर्वमेव अस्य रचना जाता, यतोहि तदनन्तरं तु बौद्धधर्मस्य पतनकालः समारब्धः आसीत्। तृतीयः प्रसङ्गः अस्ति मुद्राराक्षसे भरतवाक्ये म्लेच्छानाम् उल्लेखः। बिल्सन् महोदयः म्लेच्छानां तात्पर्यं पठानेषु गृह्णाति, अतः स विशाखदत्तस्य समयम् एकादशशताब्द्यां द्वादशशताब्द्यां वा स्वीकुरुते। परन्तु केचन विद्वांसः अत्र एतदपि वदन्ति यत् म्लेच्छाः तावत् हूणाः आसन्। इत्थं मतेषु समरूपतायाः नितरामभावः, अतः निश्चयेन कालधारणम् अशक्यं। परं विदुषां सर्वमान्या सम्मतिरत्र वर्तते यत् सप्तमशताब्द्यां विशाखदत्तस्य समयः आसीत् इति। विशाखदत्तस्य तावत् रचनाः काः सन्ति इति विषये तावत् इदानीं जानीमः। राजनीतिविषयकनाटकानां विरचने विशाखदत्तस्य प्रगल्भता वर्तते। वस्तुतः तेषां रचनायाः यः प्रमुखः विषयः भवति सः भवति राजनीतिः। विशाखदत्तस्य तिस्रः नाट्यरचनाः श्रूयन्ते, तेषु एका एव नाट्यरचना तावत् साकल्येन सम्पूर्णरूपेण प्राप्यते, परं ताः अन्ये द्वे रचने ग्रन्थेषु उद्धरणरूपेण मिलन्ति। अतः विशाखदत्तस्य तिस्रः रचनाः आसन् इति वक्तुं शक्यते। ताः सन्ति मुद्राराक्षसम् एतत् नाटकं वर्तते, देवीचन्द्रगुप्तम् एतदपि नाटकं वर्तते, अभिसारिकावञ्चितकम् एतदपि नाटकं वर्तते इति वक्तुं शक्यते। विशाखदत्तस्य त्रीणि नाटकानि सन्ति। एतेषु त्रिषु नाटकेषु एकं मुद्राराक्षसं सम्पूर्णरूपेण लोके प्राप्यते, अत्यन्तं प्रथितं प्रसिद्धं च वर्तते। अपरे द्वे नाटके देवीचन्द्रगुप्तम् अभिसारिकावञ्चितकं च केवलं तावत् ग्रन्थेषु विदुषाम् उद्धरणरूपेणैव प्राप्यन्ते। अस्तु,
इदानीं मुद्राराक्षसम् अस्य परिचयं कुर्मः। संस्कृतनाटकेषु मुद्राराक्षसम् अद्वितीयम्। अस्मिन् नाटके नायिकायाः अभावः वर्तते, मुद्राराक्षसे विदूषकः अपि नास्ति। नायिका विदूषकयोरभावे अपि एतत् नाटकम् अत्यन्तं चमत्कारावहम् इति आश्चर्यास्पदम्। मुद्राराक्षसे नाटककारः समाजस्य प्रत्येकं वर्गं प्रदर्शयितुं चेष्टते। कविना मौर्ययुगस्य विशुद्धा कूटनीतियुक्ता राजनीतिः, धार्मिकदशा, नैतिकदशा प्रदर्शिता। व्यावहारिक आदर्शस्थापनमेव प्रयोजनं मनसि निधाय मन्ये अस्य नाटकस्य रचना कृता वर्तते। मुद्राराक्षसे सप्त अङ्काः सन्ति। नाट्यभेदेषु अयं नाटकं वर्तते। अस्य नायकः चन्द्रगुप्तः, स धीरोदात्तः नायकः वर्तते। अस्मिन् प्रधानरसः वीरः वर्तते, अङ्गीरसः। इत्थं तावत् नाट्यशास्त्रीयपरिचयः मुद्राराक्षसस्य। नाटककारः नाटकस्य नाम मुद्राराक्षसम् इति करोति। अत्र मुद्राराक्षस इति नाम विषये किञ्चित् चर्चां कुर्मः। अत्र मुद्रया राक्षसनिग्रहस्य घटना अत्यन्तं विस्मयकारीरूपेण वर्णिता वर्तते। मुद्रया गृहीतं राक्षसं तद् अधिकृत्य कृतो ग्रन्थः नाटकं वा मुद्राराक्षसम् इति अस्य नाम औचित्यं। नाम कार्यं गर्भितार्थप्रकाशकं नाटकस्य इति वदन्ति। अतः गर्भितार्थप्रकाश सुतरां गर्भितार्थम् एतत् नाम प्रकाशयति, अतः युक्तियुक्तं नाम। मुद्राराक्षसनाटकस्य रचना नन्दवंशस्य महामात्यं राक्षसं केन्द्रीकृत्य वर्तते। चाणक्यः इच्छति यत् राक्षसः चन्द्रगुप्तस्य महामात्यः भवेत्, महामन्त्री भवेत् इति। राक्षसः नन्दवंशस्य अनन्यभक्तः वर्तते। स अत्यन्तं तावद्दृढमनाः राजनीतिज्ञः वर्तते। यदि सः कथमपि चन्द्रगुप्तस्य प्रधान आमात्यपदं स्वीकुर्यात् चेत् चन्द्रगुप्तस्य राज्यम् अक्षुण्णं स्यात्, कोऽपि तं विचालयितुं न शक्ष्यति इति मनसि निधाय चाणक्यः तं चन्द्रगुप्तस्य महामात्यं कर्तुं चेष्टते। नन्दस्य सेनापतिः चाणक्यसाहाय्येन नन्दवंशं विनाश्य मगधराजसिंहासनम् अधितिष्ठति। चाणक्यः स्वगुप्तचरैः इमां सूचनां प्राप्नोति यत् कुसुमपुरनामके नगरे नन्दामात्यस्य राक्षसस्य विश्वस्ताः तिस्रः व्यक्तयः तस्य निर्देशानुसारं कार्यं कुर्वन्तः सन्ति इति। तत्रैव तेषु अन्यतमस्य चन्दनदासस्य गृहे राक्षसेन स्वपरिवारः गोपाल्ये स्थापितः अस्ति। कुसुमपुरे समायोज्यमाणे विजयनिमित्तके कौमुदीमहोत्सवे राक्षसः चन्द्रगुप्तस्य हत्याषड्यन्त्रं निर्माति। चन्द्रगुप्तः स्वविजयनिमित्तकम् एकम् उत्सवं कर्तुं वाञ्छति कुसुमपुरनामके नगरे। तत्र राक्षसः एतद् यदा विजानाति तदा हत्याषड्यन्त्रं रचयति। परं स्वचार चक्षुषा चाणक्यः अपि एतद् विजानाति यत् राक्षसः किं षड्यन्त्रम् आरचयति इति। अतः चन्द्रगुप्तं निषेधयति चाणक्यः महोत्सवस्य आयोजनाय। चाणक्यः एतेन चाणक्यचन्द्रगुप्तयोर्मध्ये किञ्चित् वैमनस्यं प्रतिभाति। वस्तुतः तयोर्मध्ये वैमनस्यं नास्ति, परन्तु चाणक्यस्य इयं कूटनीतिरस्ति यत् बहिस्तः वैमनस्योत्पादनं, येन राक्षसं वञ्चयितुं शक्येत। तयोर्मध्ये वैमनस्योत्पादनस्य वार्तां श्रुत्वा राक्षसः चाणक्यस्योपरि स्वकीयं विजयं मनुते। एतेन अत्यन्तं हृष्टमनाः राक्षसः स्वीकुरुते यत् मया चाणक्यः जितः इति। परम् अन्ते किं भवति, चाणक्यः स्वगुप्तचरद्वारा राक्षसनामाङ्कितमुद्रां प्राप्नोति। अस्याः मुद्राकारणात् एव अन्ते राक्षसं स पराजयति। राक्षसः पराजितो भवति। अन्ते चाणक्यः तावत् राक्षसं प्रशंसति। इत्थं राक्षसः चन्द्रगुप्तस्य प्रधानामात्यपदमपि स्वीकरोति। इत्थं चाणक्यस्य राक्षसोपरि विजयं भवति। चाणक्यः अन्ते शिखाबन्धनं करोति भरतवाक्येन सम्पूर्णमिदं नाटकं पूर्णताम् एति। इत्थं तावत् सम्पूर्णं कथानकं वर्तते मुद्राराक्षसस्य। द्वितीया नाट्यकृतिः वर्तते विशाखदत्तस्य देवीचन्द्रगुप्तम्। अस्य विषये किञ्चित् यत् लभ्यते तत् तावदुच्यते। अस्याः नाट्यरचनायाः कथावस्तु अपि ऐतिहासिकमेव। अत्र गुप्तवंशीयनरेशस्य, रामगुप्तस्य दुर्बलतायाः, चन्द्रगुप्तद्वितीयस्य च प्रबलपराक्रमस्य वैभवशाली वर्णनं वर्तते। नृपः रामगुप्तः अत्यन्तं भीरुः। स शकाधिपस्य कारणेन स्वीयां पत्नीं ध्रुवस्वामिनीं शकाधिपाय प्रेषयति।
परम रामगुप्तः स्वभार्यां त्रातुं यदा न प्रभवति तदा रामगुप्तस्य भार्या ध्रुवस्वामिनी चन्द्रगुप्तं निवेदयति. चन्द्रगुप्तः ध्रुवस्वामिनी व्याजेन तस्याः वेषं धृत्वा शकाधिपं निकषा गच्छति. तत्र गत्वा शकाधिपस्य हत्यां कुरुते. इत्थं तावत् इयं घटना अत्याचारिणः शकाधिपस्य वधस्य इयं घटना अस्मिन् नाटके वर्णिता वर्तते. अत्यन्तम् इयं घटना अपि इतिहासे प्रसिद्धा वर्तते. अस्याः उल्लेखः हर्षचरिते काव्यमीमांसायामपि प्राप्यते. विशाखदत्तस्य तृतीया नाट्यकृतिः वर्तते अभिसारिका वञ्चितकम्. अस्याः उद्धरणानि अभिनवभारत्यां शृङ्गारप्रकाशे च प्राप्यन्ते. वत्सराजोदयनस्य जीवनम् आधृत्य अस्य कथावस्तु निर्मिता वर्तते. विशाखदत्तस्य नाटकानां कथावस्तु सर्वत्र ऐतिहासिकी एव भवति. ऐतिहासिककथावस्तुगुम्फने कवेर्महती विदग्धता वर्तते. अधिकं तु अभिसारिकावञ्चितकम् अस्मिन् अस्य विषये किमपि न प्राप्यते. उद्धरणेषु एव केवलम् एतत् नाट्यं विशाखदत्तस्य जीवति. अस्तु, इदानीम् अस्माभिः विशाखदत्तस्य नाट्यकृतीनां संक्षेपेण परिचयः लब्धः. इदानीं विशाखदत्तस्य नाट्यकलाविषये संक्षेपेण चर्चां कुर्मः. कथावस्तु, विशाखदत्तस्य नाट्यकृतीनां कथावस्तु इतिहासप्रसिद्धा विशेषेण वर्तते. संस्कृतनाट्यशास्त्रानुसारं कथावस्तुनः त्रयो भेदाः, त्रयः प्रकाराः प्रख्याताः सन्ति. तत्र प्रथमो भेदः प्रख्यातं, द्वितीयः उत्पाद्यं, तृतीयं मिश्रितञ्च. प्रख्यातम् इतिहासादिषु प्रसिद्धं कथावस्तु भवति, उत्पाद्यं कथावस्तु कवेः कल्पनाप्रसूतं कथावस्तु भवति, मिश्रितं च यत् इतिहासादिषु अपि प्रसिद्धं स्यात् तत्र कल्पनायाः अपि किञ्चित् पुटं स्यात् तत्र रमणीयं कथावस्तु मिश्रितम् उच्यते. विशाखदत्तस्य नाटकानां कथावस्तु इतिहासप्रसिद्धमेव भवति. मुद्राराक्षसस्य कथावस्तु इतिहासप्रसिद्धम् अस्ति. द्वितीयस्य अस्मिन् मुद्राराक्षसे घटनाविधाने चरित्रचित्रणे च कविना समानः यत्नः विहितः. कथा राजनीतिसम्बद्धा वर्तते. राजनीतिकधरातले नाटककारः औचित्यस्य विस्मयकारी निर्वाहं कुरुते. सर्वत्र औचित्यं परिपालितं, यतोहि औचित्यपालनादृते कवेः पन्थः अपि अन्यः न भवति. यतोहि अनौचित्यादृते नान्यत्रसभङ्गस्य कारणं यदि कश्चन अस्ति चेत् महाकविः तेन औचित्यं तु सर्वथा सर्वत्र परिपालनीयम् एव भवति. पात्राणां चरित्रोपस्थापनेपि विशाखदत्तस्य लेखनी अत्यन्तं सिद्धा वर्तते. यथा मुद्राराक्षसस्य प्रथमाङ्के सूत्राधारमुखेन चाणक्यवर्णनं, चाणक्यस्य यथा लोके विश्रुतिः वर्तते तद्वदेव उपस्थापनम् अतीव मनोहारी वर्तते. कौटिल्यः कुटिलमतिः स एष येन क्रोधाग्नौ प्रसभमभिदाहि नन्दवंशः, चन्द्रस्य ग्रहणमृति श्रुते स नाम्नो मौर्येन्दोर्द्विषदभियोग इत्यवैति. नन्दवंशस्य समूलोत्पाटनाय कौटिल्येन प्रतिज्ञातम् आसीत्. तादृशः कुटिलमतिः कौटिल्यः स्वीये क्रोधाग्नौ नन्दवंशं सम्यक्तया दहति. अतः उक्तं स्वीये क्रोधाग्नौ नन्दवंशः प्रसभम् अभिदाहि, बलात् नन्दवंशस्य उन्मूलनं कृतम् इति. तावत् चन्द्रगुप्तस्य व्यक्तित्वमेव वर्तते यत् तस्य अद्यापि लोके एकः कुशलराजनीतिज्ञरूपेण प्रथितिः वर्तते. चन्द्रगुप्तः कथयति, जगतः किं न विजितं मयेति प्रविचिन्त्यतां गुरौ षाड्गुण्यचिन्तायाम् आर्ये चार्ये च जाग्रति. यदा अन्ते, नाटकस्य अन्ते, गुरुः चाणक्यः चन्द्रगुप्तं पृच्छति किमपि अवशिष्टम् अपि अधिकं वाञ्छसि भो चन्द्रगुप्त, तदा चन्द्रगुप्तः कथयति किम् अधिकम् अहं वाञ्छामि, अस्य जगतः मया किं न विजितं, किं न मया लब्धं, यतोहि मम षाड्गुण्यचिन्तायां सन्धिविग्रहादि षाड्गुण्यचिन्तायाम् आर्यः भवान् मम गुरुः चाणक्यः जाग्रति. अतः किमपि अजेयः दुर्जेयो वा मत्कृते नास्ति इति. एतेनापि चन्द्रगुप्तस्योपरि चाणक्यस्य प्रभावः परिलक्ष्यते. एतेन चाणक्यस्य व्यक्तित्वं कीदृशं सुदृढम् आसीत्, स्वयं च चाणक्यः राजवैभवेन आत्मानम् अत्यन्तं दूरे स्थापयति स्म. तस्य स्वकीयं जीवनं तु अत्यन्तं सरलं, तपस्वी च
आसीत्। स्वयं राक्षसोपि चंद्रगुप्त चाणक्ययोर् विषये ब्रूते। स्वयं राक्षसः चाणक्यं प्रशंसति, चाणक्यस्य यद् बुद्धिकौशलं तस्य प्रशंसां कुरुते। उक्तं तेन स्पृशति मां कौटिल्यशिष्यो भृत्यभावेन। चाणक्यः नीत्या तावत् चन्द्रगुप्तम् आदिशति यत् मम चरणस्पर्शापेक्षया आर्य राक्षसस्य चरणस्पर्शं कुरु इति। एतेन तावत् राक्षसस्य हृदय परिवर्तनं भवति, स किमपि अन्यद् एव विभावयति स्वहृदि। अतः कथयति स्पृशति मां कौटिल्यशिष्यो भृत्यभाव अथवा विनयैवैषः स चन्द्रगुप्तस्य विनयभावम् इति स्वीकुरुते। एतेन अनन्तरं राक्षसः चन्द्रगुप्तस्य महामात्यपदस्वीकरणम् अपि स्वीकुरुते। सर्वथा स्थाने यशस्वी चाणक्यः इत्यपि राक्षस मुखाद् वचनं निर्गच्छति। एतत् चाणक्यस्य चरित्र निर्देशाय तावत् महत्त्वपूर्णं वाक्यं स्वीकर्तुं शक्यते। एकस्य पात्रस्य चरित्रविकासाय अपरस्य सदृशपात्रस्य कल्पना मनोहर्ति। मुद्राराक्षसे चाणक्यराक्षसौ चन्द्रगुप्तमलयकेतु च युगपद उपस्थापितौ वर्तेते नाट्यचातुरी विशाखदत्तस्य सर्वत्र अनुपमतामेव कलयति। मुद्राराक्षसस्य नायकः चन्द्रगुप्तः स्वगुरोः अन्धभक्तः शिष्यः। स्वप्ने अपि स्वगुरुणा साकं काल्पनिककलहेनापि तस्य हृदयं विपते। चाणक्यस्य हृदयं तस्य कृते वेदनावाक्यमेव वर्तते। परं कूटनीतिम् अनुपालयन् किञ्चित् कालं यावत् स्वातन्त्र्यमपि स्वीकरोति। एतेन कूटनीतिर्सफला भवति। राक्षसः तं मगधसिंहासने प्रतिष्ठापयितुं न वाञ्छति। स तु वस्तुतः मलयकेतुं मगधसिंहासने प्रतिष्ठापयितुं वाञ्छति। परम् अल्पबुद्धिः मलयकेतुः अत्र प्रदर्शितः स राक्षसे विश्वसितुं न अपारयत्। अतः अन्ते पराजितो भवति। विशाखदत्तस्य कृतिषु सर्वत्र ओजस्विता पौरुषं बुद्धिकौशलमेव व्याप्नोति। अतः अत्र वीररसस्य सञ्चारः पदे पदे सुलभं वर्तते। उक्तञ्च एकत्र आस्वादितद्विरदशोणितशोणशोभां सन्ध्यारुणां युवकलां शशलाञ्छनस्य जृम्भाविदारितमुखस्य मुखात् स्फुरन्तीं कोहर्तुमिच्छति हरे परिभूय दष्ट्रां। यदा चाणक्यः कुतश्चिदपि शृणोति चन्द्रगुप्तस्य स्वशिष्यस्य पराभवं तदा कियत् क्रुध्यति वक्ति च आस्वादितद्विरदशोणितशोणशोभां। येन द्विरदस्य शोणितम् आस्वादितं स्यात् तादृशं शोणशोभां सन्ध्यारुणां शशलाञ्छनस्य कलां धारयन् यः चन्द्रगुप्तः वर्तते तं परिभवितुं तावत् कः विचारयति। यः विचारयति स हरेः मुखात् तस्य भोज्यं बलात् निग्रहीतुं प्रयतते इति। अतः कथनस्य अयम् आशयः यत् सर्वथा वीररसे निमग्नम् इदं नाट्यम् इति। नाट्यस्य लोकेपि उपयोगित्वं यदि भवति चेत् तत् नाट्यं प्रशस्ततमं मन्यते। मुद्राराक्षसस्य अन्येषामपि विशाखदत्तकृतनाटकानां रचना भारतवर्षस्य राजतन्त्रकालीना वर्तते। तदानीं भारतवर्षे राजतन्त्रव्यवस्था आसीत्। सम्पूर्णो देशः लघु लघु राज्येषु विभक्तः। प्राप्ते अवसरे परस्परम् आक्रमणं भवति स्म। छलप्रपञ्चस्य व्यवहारः सर्वत्र व्याप्तः आसीत्। समाजे वर्णव्यवस्थापि आसीत्। इत्थं तात्कालिकसमाजस्य सम्यक् परिचयः अस्य नाट्यकृतिषु लभ्यते। प्रकृतिवर्णनं पुनश्च समाजस्य कृते विविधाः उपदेशाः अस्य नाट्यकृतिषु सुलभाः सन्ति। वर्तमानराजनीतिकसन्दर्भेपि विशाखदत्तस्य नाट्यकृतयः अत्यन्तम् उपयोगितां धरन्ति। प्रकृतिवर्णने एकं पद्यं तावत् अत्यन्तं मनोरमम् अत्र वर्तते। जीर्णोद्यानस्य अत्र वर्णनं वर्तते। विपर्यस्तं सौधं कुलमिवमहारम्भरचनं शरः शुष्कं साधो हृदयमिव नाशेन सुहृदं फलैर्हीना वृक्षा द्विगुणनृपयोगादिव नयास्तृणैश्छिन्ना भूमिर्मतिरिव कुनीतैरविदुषः। अत्र तावत् एकम् अन्तिमं वाक्यम् अत्यन्तं हितकारी उपदेशं जनयति। फलैर्हीनाः वृक्षाः
तथा अस्मिन् उद्याने भान्ति यथा विगुण नृपयोगात् विदुषः गुणाः संजायन्ते इति। अतः कुनीतीनां कुनृपतीनां च कीदृशी स्थितिर्भवति, तेषां योगेन लोकस्य कीदृशी स्थितिः भवति इति सर्वं विशाखदत्तस्य नाटकेषु युक्तियुक्तं विचिन्तितम् अस्ति। इत्थम् अस्माभिः विशाखदत्तस्य जीवनविषये, तस्य कृतित्वविषये, तस्य मुद्राराक्षसम् इत्यादि नाटकानां विषये च किञ्चित् परिचयः गृहीतः। अस्माभिः एतद् ज्ञातं यत् भाषादृष्ट्या, भावदृष्ट्या, शैलीदृष्ट्या, कवित्वदृष्ट्या, वस्तुयोजनया च, पुनश्च पात्राणां चरित्रोपस्थानादिक्रमेण विशाखदत्तः अत्यन्तं सुयोग्यः, सुनिपुणः नाटककारः वर्तते। एतेषां सर्वेषां विषयाणां समीक्षणेन असंशयं वक्तुं शक्यते यत् विशाखदत्तस्य नाट्यचातुरी अत्यन्तं सफला, लोकाय हितकारिणी। यद्यपि कालिदासस्य कोमलभावाः अत्र न प्राप्यन्ते, भवभूतिरिव करुणायाः अपि उद्रेकः अत्र न प्रसरति, तथापि राजनीतेः यादृशं कौशलम् अत्र समुल्लसति, तादृशराजनीतिकौशलानां लोकनीतिकौशलानां समुल्लासः अपि अन्यत्र दुर्लभः। एकम् अत्यन्तं महत्त्वपूर्णं तथ्यं यद् अस्य विशाखदत्तस्य कृतिषु आविष्कृतं वर्तते तद् अस्ति राजनीतिसदृशशुष्कविषयेऽपि वीररसस्याभिव्यञ्जना सापि अतीवमनोहरिणी, यथा शृङ्गारकाव्येषु लोकचेतांसि रञ्जितानि भवन्ति तद्वद् एव वीररसमयेऽस्मिन् काव्ये राजनीतिविषयकेऽपि लोकानां चेतांसि रञ्जितान्येव भवन्ति, अत्र लोकचेतांसि प्रवर्तितानि अध्ययनाय भवन्ति। मन्ये अस्य पाठस्य श्रवणेन भवतामपि विशाखदत्तस्य विषये अधिकाधिकज्ञानाय, विशाखदत्तप्रणीतमुद्राराक्षसादिनाटकानां गहनावगाहनाय कापि विशिष्टा प्रेरणा भविष्यति इत्येव उक्त्वा इदानीं विरमामि। अग्रिमे पाठे वयं महाकवेः श्रीहर्षस्य व्यक्तित्वविषये, तदीयनाट्यकृतीनां विषये च पठिष्यामः। अस्तु तावत्, नमो नमः, धन्यवादः।